बाणान् भासम् शृणिमपि ददानागरतलैः पुरस्तादः साम्नः पुरमितुराहो पुरुषिका सुरविटपि माटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणि गृहे शिवकारे मञ्चे परमशिव पर्यङ्क निलयम् मञ्चन्ते त्वाम् धन्याः कतिचन चिदानन्दलहरी मणिपुराधारे कम्यपि मणिपुरे हुतवहम् स्थितम् स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि धित्वा कुलपदम् सहस्रारे पद्मे सहरहसि पत्या विहरसे चरणयुगलाम् दर्विगलितैः प्रपञ्चम् सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्याम् स्वाम् भूमि भुजगनिभमद्युश्चवलयम् साङ्ख्याम् कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्दिशिकण्डै शिवयुवती पञ्चभिरपि प्रभिन्नाभिशम्भो नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंसा वसुदलकला क्षत्रिवलया विवेकाभिः सार्धम् शरणकोणापरिणतः मदीयम् सौन्दर्यम् तुहिनगिरिकन्ये